श्रीजगदम्बायै नमः। अष्टमस्कन्धः। अथ प्रथमोऽध्यायः। जनमेजय उवाच। सूर्यचन्द्र अन्वयोत्थानां नृपाणां सत्कथाश्रितं चरितं भवता प्रोक्तं श्रुतं तद् अमृत आस्पदम् अधुना श्रोतुमिच्छामि। सा देवी जगदम्बिका मन्वन्तरेषु सर्वेषु यद्यत् रूपेण पूज्यते यस्मिंश्च वै स्थाने येन च कर्मणा शरीरेण च देवेशी पूजनीया फलप्रदा येन एव मन्त्रबीजेन यत्र यत्र च पूज्यते देव्या विराटस्वरूपस्य वर्णनं च यथा तथम् येन ध्यानेन तत्सूक्ष्मे स्वरूपे स्यात् मतेः गतिः तत्सर्वं वद विप्रश्ये येन श्रेयो अहम् आप्नुयां। व्यास उवाच। शृणु राजन् प्रवक्ष्यामि देवी आराधनमुत्तमं यत्कृतेन श्रुतेन अपि नरः श्रेयो अत्र विन्दते। एवमेतत् नारदेन पृष्टः नारायणः पुरा तस्मै यद् उक्तवान् देवः योगचर्या प्रवर्तकः एकदा नारदः श्रीमान् पर्यटन् पृथिवीमिमां नारायण आश्रमं प्राप्तः गदखेदश्च दस्तिवान् तस्मै योगात्मने नत्वा ब्रह्मदेव तनु उद्भवः पर्यपृच्छत् इदं च अर्थं यत् पृष्टः भवता अनग। नारद उवाच। देवदेव महादेव पुराणपुरुषोत्तम जगत् आधार सर्वज्ञ श्लाघनीय उरुसद्गुण जगतः तत्त्वम् आद्यं यत्तत् मे वद यथा ईप्सितं जायते कुत एव इदं कुतश्च इदं प्रतिष्ठितं कुतो अन्तं प्राप्नुयात् काले कुत्र सर्वफलोदयः केन ज्ञातेन माया एषा मोहभोः नाशमाप्नुयात् कया अर्चया किं जपेन किं ध्यानेन आत्महृत्कजे प्रकाशः जायते देव तमसि अर्क उदयः यथा एतत् प्रश्नोत्तरं देव ब्रूहि सर्वम् अशेषतः यथा लोकः तरेत् अन्धतमसं तु अञ्जसा एव हि। व्यास उवाच। एवं देवर्षिणा पृष्टः प्राचीनः मुनिसत्तमः नारायणः महायोगी प्रतिनन्द्य वचो अब्रवीत्। श्रीनारायण उवाच। शृणु देवर्षिवर्य अत्र जगतः तत्त्वमुत्तमं येन ज्ञातेन मर्त्यः हि जायते न जगद्भ्रमे जगतः तत्त्वम् इत्येव देवी प्रोक्ता मयापि हि ऋषिभिः देवगन्धर्वैः अन्यैश्चापि मनीषिभिः सा जगत्सृजते देवी तया च प्रतिपाल्यते तया च नाश्यते सर्वम् इति प्रोक्तं गुणत्रयात् तस्याः स्वरूपं वक्ष्यामि देव्याः सिद्ध ऋषि पूजितं स्मरतां सर्वपापघ्नं कामदं मोक्षदं तथा। मनुः स्वायम्भुवः तु आद्यः पद्मपुत्रः प्रतापवान् शतरूपापतिः श्रीमान् सर्वमन्वन्तर अधिपः स मनुः पितरं देवं प्रजापतिम् अकल्मषं भक्त्या पर्यचरत्पूर्वं तम् उवाच आत्मभोः सुतं पुत्र त्वया कार्यं देवी आराधनमुत्तमं तत्प्रसादेन ते तात प्रजासर्गाः प्रसिद्ध्यति। एवमुक्तः प्रजासृष्टा मनुः स्वायम्भुवः विराट् जगद्योनिं तदा देवीं तपसा तर्पयत् विभुः तुष्टावदेवीं देवेशीं समाहितमतिः किल आद्यां मायां सर्वशक्तिं सर्वकारणकारणा। मनुरुवाच। नमो नमस्ते देवेशी जगत्कारणकारणे शङ्खचक्रगदाहस्ते नारायणहृद आश्रिते वेदमूर्ते जगन्मातः कारणस्थानरूपिणी वेदत्रय प्रमाणज्ञे सर्वदेव नुते शिवे माहेश्वरी महाभागे महामाये महोदये महादेव प्रिय आवासे महादेव प्रियंकरी गोप इन्द्रस्य प्रिये ज्येष्ठे महानन्दे महोत्सवे महामारी भयहरे नमो देवादिपूजिते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते। यतश्च इदं यया विश्वम् ओतं प्रोतं च सर्वदा चैतन्यम् एकम् आद्यन्तरहितं तेजसं निधिं ब्रह्मा यद् ईक्षणात् सर्वं करोति च हरिः सदा पालयति अपि विश्वेशः संहर्ता यद् अनुग्रहात् मधुकैटभसम्भूत भयार्तः पद्मसम्भवः यस्याः स्तवेन मुमुचे घोरदैत्य भव अम्बुदेः त्वं ह्रीः कीर्तिः स्मृतिः कान्तिः कमला गिरिजा सती दाक्षायणी वेदगर्भा सिद्धिदात्री सदा अभया
स्तोष्ये त्वां न नमस्यामि पूजयामि जपामि च ध्यायामि भावये वीक्षे श्रोष्ये देवी प्रसीद मे ब्रह्मा वेदनिधिः कृष्णः लक्ष्मी आवासः पुरन्दरः त्रिलोक अधिपतिः पाशी यादसां पतिः उत्तमः कुबेरः निधिनाथः अभूत् यमः जातः प्रेतराट् नैऋतः रक्षसां नाथः सोमः जातः हि अपोमयः त्रिलोकवन्द्ये लोकेशी महामाङ्गल्यरूपिणी नमस्ते अस्तु पुनर्भूयः जगन्मातः नमो नमः। श्रीनारायण उवाच एवं स्तुता भगवती दुर्गा नारायणी परा प्रसन्ना प्राह देवर्षे ब्रह्मपुत्रम् इदं वचः। देवी उवाच वरं वरय राजेन्द्र ब्रह्मपुत्र यदि इच्छसि प्रसन्ना अहं स्तवेन अत्र भक्त्या च आराधनेन च। मनुरुवाच यदि देवी प्रसन्ना असि भक्त्या कारुणिक उत्तमे तदा निर्विघ्नतः सृष्टिः प्रजायाः स्यात् तव आज्ञया। देवी उवाच प्रजासर्गः प्रभवतु मम अनुग्रहतः किल निर्विघ्नेन च राजेन्द्र वृद्धिश्च अपि उत्तरोत्तरं यः कश्चित् पठते स्तोत्रं मद्भक्त्या त्वत्कृतं सदा तेषां विद्या प्रजासिद्धिः कीर्तिः कान्ति उदयः खलु जायन्ते धनधान्यानि शक्तिः अप्रहता नृणां सर्वत्र विजयः राजन् सुखं शत्रुपरिक्षयः। श्रीनारायण उवाच एवं दत्त्वा वरान् देवी मनवे ब्रह्मसूनवे अन्तर्धानं गता च आसीत् पश्यतः तस्य धीमतः अथ लब्धवरः राजा ब्रह्मपुत्रः प्रतापवान् ब्रह्माणम् अब्रवीत् तात स्नानं मे दीयतां रहः यत्र अहं सम् अधिष्ठाय प्रजाः सृक्ष्यामि पुष्कलाः यक्ष्यामि यज्ञैः देवेशं तत्समादिश माचिरम् इति पुत्रवचः श्रुत्वा प्रजापतिपतिः विभुः चिन्तयामास सुचिरं कथं कार्यं भवेत् इदं सृजतः मे गतः कालः विपुलः अनन्तसंख्यकः धरावार्भिः प्लुता मग्ना रसं याता अखिल आश्रया इदं मच्चिन्तितं कार्यं भगवान् आदिपुरुषः करिष्यति सहायः मे यद् आदेशः अहम् आश्रितः इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशप्रसङ्गे देव्यां मनवे वरदानवर्णनं नाम प्रथमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वितीयोऽध्यायः। श्रीनारायण उवाच एवं मीमांसतः तस्य पद्मयोनेः परन्तप मनु आदिभिः मुनिवरैः मरीचि आद्यैः समन्ततः ध्यायतः तस्य नासाग्रात् विरिञ्चेः सहसा अनग वराह पोतः निरगात् एक अङ्गुलप्रमाणतः तस्य एव पश्यतः कस्तः क्षणेन किल नारद करिमात्रं प्रबवृदे तद् अद्भुततमं हि अभूत् मरीचिमुख्यैः विप्रेन्द्रैः सनकाद्यैश्च नारद तद्दृष्ट्वा सौकरं रूपं तर्कयामास पद्मभूः किम् एतत् सौकरव्याजं दिव्यं सत्त्वम् अवस्थितम् अति आश्चर्यम् इदं चातं नासिकायाः विनिसृतं दृष्टः अङ्गुष्ठशिरोमात्रः क्षणात् शैलेन्द्रसन्निभः अहोस्वित् भगवान् किं वा यज्ञः मे खेदयन्मनः इति तर्कयतः तस्य ब्रह्मणः परमात्मनः वराहरूपः भगवान् जगर्ज अचलसन्निभः विरिञ्चिः हर्षयामास संहतांश्च द्विजोत्तमान् स्वगर्जशब्दमात्रेण दिक्प्रान्तम् अनुनादयन् ते निशम्य स्वखेदस्य क्षयिष्णुं गुर्गुरस्वनं जनः तपः सत्यलोकवासिनः अमरवर्यकाः छन्दोमयैः स्तोत्रवरैः ऋक्साम अथर्वसम्भवैः वचोभिः पुरुषं तु आद्यं द्विजेन्द्राः पर्यवाकिरन् तेषां स्तोत्रं निशम्य आद्यः भगवान् हरिः ईश्वरः कृपा अवलोकमात्रेण अनुगृहीत्वा आविश
अकर्षत् तस्य अन्तर्विशतः क्रूरसठाघात प्रपीडितः समुद्रः अथ अब्रवीत् देव रक्ष मां शरण आर्तिहन् इति आकर्ण्य समुद्रोक्तं वचनं हरिः ईश्वरः विदारयन् जलचरान् जगाम अन्तर्जले विभुः इतस्ततो अभिधावन् सन् विचिन्वन् पृथिवीं धराम् आग्राय सर्वेशः धराम् आसादयत् शनैः अन्तर्जलगतां भूमिं सर्वसत्त्व आश्रयां तदा भूमिं स देवेशः दंष्ट्रिया उद आजहारतां तां समुद्धृत्य दंष्ट्राग्रे यज्ञेशः यज्ञपूरुषः शुशुभे दिग्गजः यद्वत् उद्धृत्य अथ सुपद्मिनीं तं दृष्ट्वा देवदेवेशः विरिञ्चिः मनुस्वराट् तुष्टाववाग्भिः देवेशं दंष्ट्र उद्धृत वसुन्धरं ब्रह्म उवाच जितं ते पुण्डरीका च भक्तानाम् आर्तिनाशन कर्वीकृत असुर आधार सर्वकामफलप्रद इयं च धरणी देव शोभते वसुधा तव पद्मिनीव सुपत्राढ्या मतङ्गज कर उद्धृता इदं च ते शरीरं वै शोभते भूमिसङ्गमात् उद्धृत अम्बुज शुण्डाग्र करीन्द्र तनुसन्निभं नमो नमस्ते देवेशे सृष्टिसंहारकारक दानवानां विनाशाय कृतनानाकृते प्रभो अग्रतश्च नमस्ते अस्तु पृष्ठतश्च नमो नमः सर्व अमर आधारभूत बृहद्धाम नमोऽस्तु ते त्वया अहं च प्रजासर्गे नियुक्तः शक्तिब्रह्मितः त्वदाज्ञावशतः सर्गं करोमि विकरोमि च त्वत्सहायेन देवेशात् अमराश्च पुरा हरे सुधां विवेजिरे सर्वे यथा कालं यथा बलम् इन्द्रः त्रिलोकी साम्राज्यं लब्ध्वा त्वन्निषेधतः लब्धवान् त्वन्निदेशतः भुनक्ति लक्ष्मीं बहुलां सुरसङ्गप्रपूजितः वह्निः पावकतां लब्ध्वा जठरादि विभेदतः देवासुरमनुष्याणां करोति आप्यायनं तथा धर्मराजः अथ पितॄणामधिपः सर्वकर्मदृक् कर्मणां फलदाता असौ तन्नियोगात् अधीश्वरः नैऋतः रक्षसामीशः यक्षः विघ्नविनाशनः सर्वेषां प्राणिनां कर्मसाक्षी त्वत्तः प्रजायते वरुणः यादसामीशः लोकपालः जलाधिपः त्वदाज्ञाबलमाश्रित्य लोकपालत्वमागतः वायुः गन्धवकः सर्वभूत प्राणनकारणं जातः तव निदेशेन लोकपालः जगद्गुरुः कुबेरः किन्नरादीनां यक्षाणां जीवन आश्रयः आज्ञा अन्तर्गतः सर्वलोकपेषु च मान्यभूः ईशानः सर्वरुद्राणाम् ईश्वर अन्तःकरः प्रभुः जातः लोकेशवन्द्यः असौ सर्वदेव अधिपालकः नमस्तुभ्यं भगवते जगदीशाय कुर्महे यस्य अंशभागाः सर्वे हि जाताः देवाः सहस्रशः नारद उवाच एवं स्तुतः विश्वसृजा भगवान् आदिपुरुषः लीला अवलोकमात्रेण अपि अनुग्रहम् अवासृजत् तत्र एव अभ्यागतं दैत्यं हिरण्याक्षं महासुरं रुन्दानम् अध्वनः भीमं गदया ताडयत् हरिः तद् रक्तपङ्कदिग्धाङ्गः भगवान् आदिपुरुषः उद्धृत्य धरणीं देवः दंश्या लीलया अप्सुतां निवेश्य लोकनाथ ईशः जगाम स्थानम् आत्मनः एतद् भगवतः चित्रं धरणि उद्धरणं परं शृणुयात् यः पुमान् यश्च पठेत् चरितम् उत्तमं सर्वपापविनिर्मुक्तः वैष्णवीं गतिम् आप्नुयात् इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रयां संहितायाम् अष्टमस्कन्धे धरणी उद्धरणवर्णनं नाम द्वितीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।
अथ तृतीयोऽध्यायः श्रीनारायण उवाच महीं देवः प्रतिष्ठाप्य यथा स्थाने च नारद वैकुण्ठलोकम् अगमत् ब्रह्म उवाच स्वम् आत्मजं स्वयंभुव महाबाहो पुत्र तेजस्विनाम्बर स्थाने महीमये तिष्ठ प्रजाः सृज यथा उचितं देशकालविभागेन यज्ञेशं पुरुषं यज उच्च अवच पदार्थैश्च यज्ञसाधनकैः विभो धर्मम् आचर शास्त्रोक्तं वर्णाश्रमनिबन्धनम् एतेन क्रमयोगेन प्रजावृद्धिः भविष्यति पुत्र अनुत्पाद्य गुणतः कीर्त्या कान्त्या आत्मरूपिणः विद्या विनय संपन्नान् सदाचारवतां वरान् कन्याश्च दत्त्वा गुणवत् यशोवद्भ्यः समाहितः मनः सम्यक् समादाय प्रधानपुरुषे परे भक्तिसाधनयोगेन भगवत्परिचर्यया गतिम् इष्टां सदा वन्द्यां योगिनां गमिता भवान् इति आश्वास्य मनुं पुत्रं पद्मयोनिः प्रजापतिः प्रजासर्गे नियम्य अमुं स्वधाम प्रत्यपद्यथ प्रजाः सृजत पुत्र इति पितृआज्ञां सम् आददत् स्वयंभुवः प्रजासर्गम् अकरोत् पृथ्वीपतिः प्रियव्रत उत्तानपादौ मनुपुत्रौ महा ओजसौ कन्याः तिस्रः प्रसूताश्च तासां नामानि मे शृणु आकूतिः प्रथमा कन्या द्वितीया देवहूतिका तृतीया च प्रसूतिर्हि विख्याता लोकपावनी आकूतिं रुचये प्रादात् कर्दमाय च मध्यमा दक्षाय अदात् प्रसूतिं च यासां लोके इमाः प्रजाः रुचेः प्रजज्ञे भगवान् यज्ञः नाम आदिपुरुषः आकूत्यां देवहूत्यां च कपिलः असौ च कर्दमात् साङ्ख्य आचार्यः सर्वलोके विख्यातः कपिलः विभुः दक्षात् प्रसूत्यां कन्याश्च बहुशः जज्ञिरे प्रजाः यासां सन्तानसम्भूताः देवतिर्यङ्नरादयः प्रसूता लोकविख्याताः सर्वे सर्गप्रवर्तकाः यज्ञश्च भगवान् स्वयंभुवम् अन्तरे स्वायंभुव मन्वन्तरे विभुः मनुं ररक्ष रक्षोभ्यः यामैः देवगणैः वृतः कपिलो अपि महायोगी भगवान् स्व आश्रमे स्थितः देवहूत्यै परं ज्ञानं सर्व अविद्यानिवर्तकं सविशेषं ध्यानयोगम् अध्यात्मज्ञाननिश्चयं कापिलं शास्त्रमाख्यातं सर्व अज्ञानविनाशनम् उपदिश्य महायोगी स ययौ पुलहाश्रमम् अद्यापि वर्तते देव सांख्य आचार्यः महा आशयः यन्नाम स्मरणेन अपि सांख्ययोगश्च सिद्ध्यति तं वन्दे कपिलं योगाचार्यं सर्ववरप्रदम् एवमुक्तं मनोः कन्यावंशवर्णनम् उत्तमं पठतां शृण्वतां चापि सर्वपापविनाशनम् अतः परं प्रवक्ष्यामि मनुपुत्र अन्वयं शुभं यद् आकर्णनमात्रेण परं पदम् अवाप्नुयात् द्वीपवर्षसमुद्रा समुद्रादिव्यवस्था यत्स्तुतैः कृता व्यवहारप्रसिद्ध्यर्थं सर्वभूतसुख आप्तये इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशविस्तारे स्वायम्भुवमनुवंशकीर्तनं नाम तृतीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः श्रीनारायण उवाच मनोः स्वायम्भुवस्य आसीत् ज्येष्ठः पुत्रः प्रियव्रतः पितुः सेवापरः नित्यं सत्यधर्मपरायणः प्रजापतेः दुहितरं स्वरूपां विश्वकर्मणः बर्हिष्मतीं च उपयेमे समानां शीलकर्मभिः तस्यां पुत्रान् 10 गुणैः अन्वितान् भवितात्मनः जनयामास कन्यां च ऊर्जस्वतीं च यवीयसीम् आग्निद्रश्च युग्मजिह्वश्च यज्ञबाहुः तृतीयकः महावीरः चतुर्थस्तु पञ्चमः रुक्मशुक्रकः घृतपृष्ठश्च सवनः मेधातिश्च अथ अष्टमः वीतिहोत्रः कविः च इति 10 एते वह्निनामकाः एतेषां 10 पुत्राणां त्रयो अपि आसन् विरागिणः कविश्च सवनश्च एव महावीर इति त्रयः आत्मविद्या परिष्णाताः सर्वे ते हि
ऊर्ध्वरेतसः आश्रमे परमहंस आख्ये निःस्पृहाः हि अभवत् मुदा अपरस्यां च जायायां त्रयः पुत्राश्च जज्ञिरे उत्तमः तामसश्चैव रैवतश्च इति विश्रुताः मन्वन्तर अधिपतयः एते पुत्राः महा ओजसः प्रियव्रतः स राजेन्द्रः बुभुजे जगतीम् इमाम् 11 अर्बुद अब्धानाम् अव्याहतबल इन्द्रियः यदा सूर्यः पृथिव्याश्च विभागे प्रथमे अतपत् भागे द्वितीये तत्र आसीत् अन्धकार उदयः किल एवं व्यतिकरं राजा त्रिलोक्य मनसा चिरं प्रशास्ति मयि भूव्यां च तमः प्रादुर्भवेत् कथम् एवं निवारयिष्यामि भूमौ योगबलेन च एवं व्यवसितः राजा पुत्रः सायम्भुवस्य सह रथेन आदित्यवर्णेन सप्त कृत्वा प्रकाशयन् तस्यापि गच्छतः राज्ञः भूमौ यद् रथनेमयः पतिताः ते समुद्र आख्यां बेजिरे लोकहेतवे जाताः प्रदेशाः ते सप्तद्वीपा भूमौ विभागशः रथनेमी समुत्ताः ते परिकाः सप्त सिन्धवः यथा आसन् ततः सप्तभुवः द्वीपाहि ते स्मृताः जम्बूद्वीपः प्लच्छद्वीपः शाल्मलीद्वीपसंज्ञकः कुशद्वीपः क्रौञ्चद्वीपः शापद्वीपश्च पुष्करः तेषां च परिमाणं तु द्विगुणं च उत्तरोत्तरं समन्ततश्च उपक्लृप्तं बहिः भागक्रमेण च क्षारोद इच्छुरसोधौ च सुरोधश्च घृतोदकः क्षीरोदः दधिमण्डोदः शुद्धोदः च इति ते स्मृताः सप्त एते प्रतिविख्याताः पृथिव्यां सिन्धवः तदा प्रथमः जम्बुद्वीपाख्यः यः क्षारोदेन वेष्टितः तत्पतिं विददे राजा पुत्रम् आग्नेयद्रसंज्ञकं प्लक्षद्वीपे द्वितीये अस्मिन् द्वीपे इक्षुरससम्प्लुते जातः तद् अधिपः प्रयव्रत इद्मजिह्वकः शाल्मलीद्वीपये तस्मिन् सुरा उदति परिप्लुते यज्ञबाहुं तद् अधिपं करोति स्म प्रियव्रतः कुशद्वीपे अतिरम्ये च घृत उदेन उपवेष्टिते हिरण्यरेथा राजा अभूत् प्रियव्रत तनूजनिः क्रौञ्चद्वीपे पञ्चमे तु क्षीरोद परिसम्प्लुते प्रियव्रतः घृतपृष्ठः पतिः आसीत् महाबलः शाकद्वीपे चारुतरे दधिमण्डोद सङ्कुले मेधातिथिः अभूत् राजा प्रियव्रत सुतः वरः पुष्करद्वीपके शुद्धोदक सिन्धुसमाकुले वीतिहोत्रः प्रबभूव असौ राजा जनकसम्मतः कन्याम् ऊर्जस्वती नाम्नीं ददौ उशनसे विभुः आसीत् तस्यां देवयानी कन्या काव्यस्य विश्रुता एवं विभज्य पुत्रेभ्यः सप्तद्वीपान् प्रियव्रतः विवेकवशगः भूत्वा योगमार्ग आश्रितः अभवत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् अष्टमे स्कन्धे भुवनकोशविषये प्रियव्रत वंशवर्णनं नाम चतुर्दशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः। श्रीनारायण उवाच देवर्षेषु विस्तारं दीपवर्षविभेदतः भूमण्डलस्य सर्वस्य यथा देव प्रकल्पितं समासात् सम्प्रवक्ष्यामि न अलं विस्तरतः क्वचित् जम्बूद्वीपः प्रथमतः प्रमाणे लक्षयोजनः विशालः वर्तुल आकारः यदा अब्जस्य च कर्णिका नववर्षाणि यस्मिंश्च नवसहस्रयोजनैः आयामैः परिसङ्ख्यानि गिरिभिः परितः श्रितैः अष्टाभिः दीर्घरूपैश्च सुविभक्तानि सर्वतः धनुर्वत् संस्थिते ज्ञेये 2 वर्षे दक्षिण उत्तरे दीर्घाणि तत्र 4 चतुरस्रम् इलावृतं मध्यवर्षं यत् नाभ्यां सुप्रतिष्ठितः सौवर्णः गिरिराजो अयं लक्षयोजनमुश्रितः कर्णिकारूप एव अयं भूगोळकमलस्य च मूर्ध्नि 32,000 विततः तु अयं मूले 16,000 तावता अन्तर्गतः क्षितौ
बिलावृतस्य उत्तरतः नीलः श्वेतश्च शृङ्गवान् त्रयः वै गिरयः प्रोक्ताः मर्यादा अवधयः त्रिषु रम्यकाख्ये तथा वर्षे द्वितीये च किरण्मये कुरुवर्षे तृतीये तो मर्यादां व्यञ्जयन्ति ते प्रागायता उभयतः क्षारोधौ अवधयः तथा 2,000 पृथुतराः तथा एकशकक्रमात् पूर्वात् च उत्तरस्यां दशांशात् अधिक अंशतः धैर्य एव ह्रसन्ति इमे नाना नदनदीयुताः इलावृतात् दक्षिणतः निषदः हेमकूटः हिमालयश्च इति त्रयः प्राग्विस्तीर्णाः सुशोभनाः उत्सेद बाजः ते योजनैः परिकीर्तिताः हरिवर्षं किं पुरुषं भारतं च यथा तथं विभागात् कथयन्ति एते मर्यादा गिरयः त्रयः इलावृतात् पश्चिमतः माल्यवान् नाम पर्वतः पूर्वेण च ततः श्रीमान् दन्दमादनपर्वतः आनीलनिषदं तु एतौ च आयतौ 2,000तः योजनैः पृथुतां यातौ मर्यादाकारकौ गिरि खेतुमाल आख्य भद्राश्व वर्षयोः प्रतितौ च तौ मन्दरश्च तथा मेरुमन्दरश्च सुपार्श्वकः कुमुदश्च इति विख्याता गिरयः मेरुपादकाः योजन अयुतविस्तार उन्नाहाः मेरोः चतुर्दिशम् अवष्टम्बकराः ते तु सर्वतः अभिविराजिताः एतेषु गिरिषु प्राप्ताः पादपाश्चूत जम्बुनि कदम्ब न्यग्रोध इति 4 पर्वताः स्थिताः केतवः गिरिराजेषु 1100 उच्छ्रयाः तावद् विटपविस्ताराः शताख्य परिणाहिनः 4 हृदाः तेषु पयो मधु इक्षु सज्जलाः यद् उपस्पर्शिनः देवाः योगैश्वर्याणि विन्दते देव उद्यानानि 4 भवन्ति ललनासुकाः नन्दनं चैत्ररथकं वैभ्राजं सर्वभद्रकम् येषु स्थित्वा अमरगणाः ललनायुत संयुताः उपदेवगणैः गीतमहिमानः महाशयाः विहरन्ति स्वतन्त्राः ते यथा कामं यथा सुखं मन्दर उत्सङ्गसंस्थस्य देवचूतस्य मस्तकात् 1100 उष्ट्रायात् फलानि अमृतभाञ्जि च गिरिकूट प्रमाणानि सुस्वादूनि मृदूनि च तेषां विशीर्यमाणानां फलानां सुरसेन च अरुणोद सवर्णेन अरुणोदा प्रवर्तते नदी रम्यजला देव दैत्यराज प्रपूजिता अरुणाख्या महाराज वर्तते पापहारिणी पूजयन्ती च तां देवीं सर्वकामफलप्रदां नाना उपहारबलिभिः कल्मषग्नि अभयप्रदां तस्याः कृप अवलोकेन क्षेम आरोग्यं व्रजन्ति ते कृपा अवलोकेन क्षेम आरोग्यं व्रजन्ति ते आद्या माया अतुला अनन्ता पुष्टिः ईश्वरमालिनी दुष्टनाशकरी कान्तिदायिनी इति स्मृता भुवि अस्याः प्रभावेण जाम्बूनदम् उदावहत इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् अष्टमस्कन्धे भुवनलोकवर्णने द्वीपवर्षविभेदवर्णनं नाम 5मोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ 6ठोऽध्यायः। श्रीनारायण उवाच अरुणोदा नदी यातो मया प्रोक्ता च नारद मन्दरात् निपतन्ति सा पूर्वेण इलावृतं प्लवेत् यज्जोषणात् भवान्याः च अनुचरीणां स्त्रियामपि यक्षगन्धर्वपत्नीनां देहगन्धवः अनिलः वासयति अभितः भूमिं 10 योजनसङ्ख्यया एवं जम्बूफलानां च तुङ्गदेश निपातनात् विशीर्यताम् अनस्तीनां कुञ्जर अङ्गप्रमाणिनां वरसेन च नदी जम्बूनाम्नि मेरु आख्य
आख्य मन्दरात् पतन्ति भूमिभागे च दक्षिणे इलावृतं गता देवी जम्बूफल आस्वादतुष्टा जम्बुवादिनी स्मृतां तत्रत्यानां च लोकानां देव नाग ऋषि रक्षसां पूजनीयपदामान्या सर्वभूतदयाकरी पावनी पापिनां रोगनाशिनी स्मरतामपि कीर्तिता विघ्नसंहर्त्री माननीया दिवौकसां कोकिलाक्षी कामकला करुणा कामपूजिता कठोरविग्रहाधन्या नाकिमान्या गभस्तिनी येभिः नामपदैः कामं जपनीया सदा नृणां जम्बूनदी रोदसौर्या मृत्तिका तीरवर्तिनी जम्बूरसेन अनुविद्यमाना वायु अर्कयोगतः विद्याधर अमरस्त्रीणां भूषणं विविधं महत् जाम्बूनदं सुवर्णं च प्रोक्तं देवविनिर्मितं यत् सुवर्णं च विबुधाः योषिद्भिः कामुकाः सदा मुकुटं कटिसूत्रं च केयूरादीन् प्राकुर्वते महाकदम्बः सम्प्रोक्तः सुपार्श्वगिरिसंस्थितः तस्य कोठरदेशेभ्यः पञ्चदाराश्च याः स्मृताः सुपार्श्वगिरिमूर्ध्नि इह पतन्ति एता भुवं गताः मधुदाराः पञ्चताः तु पश्चिमे इलावृतं प्लुताः याश्च उपभुज्यमानानां देवानां मुखगन्धभृत् वायुः समन्ततः अगच्छत् शतयोजनवासनः धारेश्वरी महादेवी भक्तानां कार्यकारिणी देवपूजा महोत्साह कालरूपा महानना वसते कर्मफलदा कान्तारग्रहणेश्वरी कराळदेहा कालांगी कामकोटि प्रवर्तिनी इति एतैः नामभिः पूजा देवी सर्वसुरेश्वरी एवं कुमुदारूढः यः नाम्ना शतबलः वटः तत्स्कन्धेभ्यः अधोमुखाश्च नदाः कुमुदमूर्धतः पयो दधि मधु घृत गुड अन्नादि अम्बरादिभिः शय्या आसनादि आभरणैः सर्वे कामदुगाश्च ते उत्तरेण इलावृतं ते प्लावयन्ति समन्ततः मीनाक्षी तत्तले देवी देवासुरनिषेविता नीलाम्बरा रौद्रमुखी नील अलकयुताश्च सा नाकिनां देवसङ्गानां फलदा वरदा च सा अतिमान्या अतिपूज्या च मत्तमादङ्गगामिनी मदन उन्मादिनी मानप्रियांतरा मारवेगधरा मारपूजिता मारमादिनी मयूरवरशोभाढ्या शिखिवाहनगर्भभूः येभिः नामपदैः वन्द्या देवी सा मीनलोचना जपतां स्मरतां मानदात्री च ईश्वरसङ्गिनी तेषां नदानां पान अनुगतचेतसां प्रजानां न कदाचित् स्यात् वलिफलितलक्षणं क्लमस्वेद आदि दौर्गन्ध्यं जरा आमय मृतिभ्रमाः शीतोष्णवातवैवर्ण्य मुख उपप्लव संयुता संचयाः न आपदैश्च एव जायन्ते यावत् जीवं सुखं भवेत् नैरन्तर्येण तत्स्यात् वै सुखं निरतिशायकं तथ ऊर्ध्वं प्रवक्ष्यामि सन्निवेशं च तद्गिरेः स्वर्णमय नाम्नः वै सुमेरोः पर्वताः पृथक् गिरयः विंशतिपराः कर्णिकाया इव इहते केसरीभूय सर्वे अपि मेरोः मूलविभागके परितश्च उपक्लृप्ताः ते तेषां नामानि शृण्वतः कुरङ्ग कुरगश्चैव कुसुम्बः अथ विकङ्गतः त्रिकूटः शिशिरश्चैव पतङ्गः रुचकः तथा निषदश्च श्रीनिवासः कपिलः शङ्ख एव च वैडूर्यश्च आरुदिश्चैव हंसः ऋषभ एव च नागः कालञ्जरश्चैव नारदश्च इति 20 इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने अरुणोद आदीन
अरुणोदादिनदीनां निसर्गस्थानवर्णनं नाम षष्ठोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। सप्तमोऽध्यायः। श्रीनारायण उवाच गिरिं मेरुं च पूर्वेण द्वौ च 18 योजनैः सहस्रैः आयतौ च उदग् 200 पृथु उच्चकौ जठरः देवकूटश्च तौ एतौ गिरिवर्यकौ मेरोः पश्चिमतः अद्रि द्वौ पवमानः तथा अपरः पारियात्रश्च तौ तावद्विख्यातौ तुङ्गविस्तरौ मेरोः दक्षिणतः ख्यातौ कैलासकरवीरकौ प्रागायातौ पूर्ववृत्तौ महापर्वतराजकौ एवं च उत्तरतः मेरोः त्रिशृङ्गमकरौ गिरि एतैश्च अद्रिवरैः अष्टसङ्ख्यैः परिवृतः गिरिः सुमेरुः काञ्चनगिरिः परिव्राजन् रविः यथा मेरोः मूर्धनि धातुर्हि पुरी पङ्कजजन्मनः मध्यतश्च उपक्लृप्ता इयं 10 योजनैः समानचतुरस्रां च शातकौम्बमयीं पुरीं वर्णयन्ति महात्मानः पर अवरविदः बुधाः तां पुरीम् अनुलोकानाम् अष्टानाम ईशिषां परा पुर्यः प्रख्यात सौवर्णरूपाः ताश्च यथादिशं यथारूपं सार्धेन अत्र 100 प्रतिमाः कृताः मेरोः 9 पुराणी स्युः मनोवती अमरावती तेजस्वती संयमनी तथा कृष्णांगना अपरा श्रद्धावती गन्धवती तथा च अन्या महोदया यशोवती च ब्रह्मा इन्द्र वह्नि आदीनां यथाक्रमं तत्रैव यज्ञलिङ्गस्य विष्णोः भगवतः विभोः वामपाद अङ्गुष्ठनख निर्भिन्नस्य च नारद अंड ऊर्ध्वभागरन्ध्रस्य मध्यात् संविशति दिवः मूर्धनि अवततार इयं गंगा संविशति विभो लोकानाम् अखिलानां च पापहारी जल आकुला इयं च साक्षात् भगवत्पदी लोकेषु विश्रुता कालेन महता सा तु युगसाहस्रकेण तु दिवः मूर्धानमागत्य देवी देवनदीश्वरी यत्तद् विष्णुपदं नाम स्थानं त्रैलोक्यविश्रुतम् औत्थानपदिः यत्र आस्ते ध्रुवः परमपावनः भगवत्पादयुगलं पद्मकोशरजः ददत् अद्यापि आस्ते स राजर्षिः पदवीम् अचलां श्रितः तत्र सप्तर्षयः तस्य प्रभावज्ञाः महाशयाः प्रदक्षिणं प्रक्रमन्ति सर्वलोकहित ईप्सवः आत्यन्तिकी सिद्धिः इयं तपतां सिद्धिदायिनी आद्रियन्ते च शिरसा जटाजूट उषितेन च ततो विष्णुपदात् देवी न 1,000 कोटिभिः विमानैः आकुले देवयाने अवतरति च सा चन्द्रमण्डलम् आप्लाव्य पतन्ति ब्रह्मसद्मनि चतुर्धा विद्यमाना सा ब्रह्मलोके च नारद चतुर्भिः नामभिः देवी चतुर्दिशम् अभिसृता सरितां च नदीनां च पतिमेव अन्वपद्यत सीता च अलकनन्दा च चतुः भद्रा इति नामभिः सीता च ब्रह्मसदनात् शिखरेभ्यः श्माभृतां केसर अभिदनाम्ना च प्रस्रवन्ती च स्वर्णदी गन्धमादनमूर्ध्नि इह पतिता पापहारिणी अन्तरेण तो भद्राश्व वर्षं प्राच्यां समागता क्षारोदधिं गता सा तो द्युनदी देवपूजिता तथो माल्यवतः शृङ्गा द्वितीया परिनिर्गता तथो वेगवती भूत्वा केतुमालं समागता चक्षुर्नाम्नी देवनदी प्रतीच्यां दिशि उपागता सरितां पतिम् आविष्टा सा गंगा देववन्दिता ततः तृतीया धारा तो नाम्ना ख्याता च नारद पुण्या च अलकनन्दा वै दक्षिणेन अब्जभूपदात् वनानि गिरिकूटानि सम् अतिक्रम्य च आगता हेमकूटं गिरिवरं प्राप्ता अथो अपि इह निर्गता अतिवेगवती भूत्वा भारतं च आगता अपरा दक्षिणं जलधिं प्राप्ता तृतीया सा सरिद्वरा
यस्याः स्नानाय सरतां मनुजानां पदे पदे राजसूय अश्वमेधादि फलं तु न हि दुर्लभं ततश्चतुर्थी दारातो शृङ्गवत् पर्वतात् पुनः भद्रा अभिदा संस्रवन्ति कुरून् सन्तर्प्य च उत्तरान् समुद्रं सम् अनुप्राप्ता गंगा त्रैलोक्यपावनी अन्ये नदाश्च नद्यश्च वर्षे वर्षे अपि सन्ति बहुशः मेरुमन्दार प्रसूताश्चैव नारद तत्रापि भारतं वर्षं कर्मक्षेत्रम् उशन्तिः अन्यानि च 8 वर्षाणि भौम स्वर्गप्रदानि च स्वर्गिणां पुण्यशेषस्य भोगस्थानानि नारद पुरुषाणां च अयुतायुः वज्र अंगाः देवसन्निभाः पुरुषाः नागसाहस्रैः दशभिः परिकल्पिताः महासौरथसन्तुष्टाः कळत्राढ्याः सुखान्विताः एकवर्षानके च आयुष्य आप्तगर्भाः स्त्रियः अपि हि त्रेतायुगसमः कालः वर्तते सर्वदा एव हि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने पर्वतनदीवर्षादि वर्णनं नाम सप्तमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः। श्रीनारायण उवाच तेषु वर्षेषु देवेशाः पूर्वोक्तैः स्तवनैः सदा पूजयन्ति महादेवीं जपध्यानसमाधिभिः सर्वऋतुकुसुमश्रेणी शोभिता वनराजयः फलानां पल्लवानां च यत्र शोभा निरन्तरं तेषु काननवर्षेषु वर्षपर्वतसानुषु गिरिद्रोणीषु सर्वासु निर्मल उदकराशिषु विकच उत्फलमालासु हंससारससञ्चयैः विमिश्रितेषु तेषु एव पक्षिभिः कूजितेषु च जलक्रीडादिभिः चित्रविनोदैः क्रीडयन्ती च सुन्दरी ललितभ्रूणां विलास आयतनेषु च तत्रत्याः विहरन्ति अत्र स्वैरं युवतिभिः सह नवसु अपि च वर्षेषु भगवान् आदिपुरुषः नारायण आख्यः लोकानाम् अनुग्रह रस एकदृक् देवीमाराधयन् आस्ते स च सर्वैश्च पूज्यते आत्मव्यूहेन इज्या असौ सन्निधत्ते समाहितः इलावृते तु भगवान् पद्मज अच्छिसमुद्भवः एक एव भवः देवः नित्यं वसति स अङ्गनः तत्क्षेत्रे न अपरः कश्चित् प्रवेशं वितनोति च भवान्याः शापतः तत्र पुमान् स्त्री भवति स्फुटं भवानीनाथकैः स्त्रीणाम् असङ्ख्यैः गणकोटिभिः संरुन्द्यमानः देवेशः देवं सङ्कर्षणं भजन् आत्मना ध्यानयोगेन सर्वभूतहित इच्छया तां तामसीं तुरीयां च मूर्तिं प्रकृतिम् आत्मनः उपधावते च एकाग्रह मनसा भगवान् अजः श्रीभगवानुवाच ओं नमो भगवते महापुरुषाय सर्वगुणसंख्यानाय अनन्ताय अव्यक्ताय नम इति भजे भजन्यारणपादपङ्कजं भगस्य कृष्णस्य परम्परायणं भक्तेषु अलं भावितभूतभावनं भव अपहं त्वां भव भावम् ईश्वरं यस्य माया गुणकर्मवृत्तिभिः निरीक्षतः हि अणु अपि दृष्टिः अज्यते ईश यथा नः जितमन्युरंहसा कः तं न मन्येत जिगीषुः आत्मनः असदृशः यः प्रतिभाति मायया क्षीब इव मधु आसव ताम्रलोचनः न नागवद्वः अर्हण ईशिरे ह्रिया यत्पादयोः स्पर्शनदर्शित इन्द्रियाः यमाहुः अस्य स्थिति जन्म संयमं त्रिभिः विहीनं यम् अनन्तं ऋषयः न वेद सिद्धार्थं इव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु यस्य आद्य आसीत् गुणविग्रहः महान् विज्ञानधिष्ण्यः भगवान् अजः किल यत्संवृतो अहं त्रिवृतात् स्वतेजसा वैकारिकं तामसम् ऐन्द्रियं सृजे
एते वयं यस्य वशे महात्मनः स्थिताः शकुन्ता इव सत्सूत्रयन्त्रिताः महान् अहं वैकृततामस इन्द्रियाः सृजाम सर्वे यद् अनुग्रहात् इदं यन्निर्मितां कर्हि अपि कर्मपर्वणि मायां जनो अयं गुरुसर्गमोहितः न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलय उदय आत्मने। श्रीनारायण उवाच एवं स भगवान् रुद्रः देवं सङ्कर्षणं प्रभुं इलावृतम् उपासीत देवी गणसमाहितः तथैव धर्मपुत्रः असौ नाम्ना भद्रश्रवा इति तत्कुलस्यापि पतयः पुरुषाः भद्रसेवकाः भद्राश्ववर्षे तां मूर्तिं वासुदेवस्य विश्रुतां हयमूर्तिविधातां तु हयग्रीवपदाङ्कितां परमेण समाधि अन्य आवरकेण नियन्त्रितां एवमेव च तां मूर्तिं गृह्णन्तः उपयान्ति च भद्रश्रवस ऊचुः ॐ नमो भगवते धर्माय आत्मविशोधनाय नम इति अहो विचित्रं भगवद्विचेष्टितं ग्रन्थं जनो अयं हि मिशन् न पश्यति ध्यायन् असत्यर्हि विक्रमसेवितुं निर्हृत्य पुत्रं पितरं जिजीविषुः वदन्ति विश्वं कवयः स्म नश्वरं पश्यन्ति च अध्यात्मविदः विपश्चितः तथापि मुह्यन्ति तव अजमायया सुविस्मितं कृत्यम् अजं नतोस्मितं विश्वोद्भवस्थाननिरोधकर्म ते हि अकर्तुः अङ्गीकृतम् अपि अपावृतः युक्तं न विचित्रं त्वयि कार्यकारणे सर्वात्मनि व्यतिरिक्ते च वस्तुतः वेदान् युगान्ते तमसा तिरस्कृतान् रसातलात् यः नृतुरङ्गविग्रहः प्रत्यादते वै कवये अभियाचते तस्मै नमस्ते वितत ईहितायते एवं स्तुवन्ति देवेशं हयशीर्षं हरिं च ते भद्रश्रवस नामानः वर्णयन्ति च तद्गुणान् येषां चरितम् एतद्धि यः पठेत् श्रावयेत् च यः पापकञ्चुकम् उत्सृज्य देवी लोकं व्रजेत् च सः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने इलावृतभद्राश्ववर्षवर्णनं नाम अष्टमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ नवमोऽध्यायः। श्रीनारायण उवाच हरिवर्षे च भगवान् नृहरिः पापनाशनः वर्तते योगयुक्तात्मा भक्त अनुग्रहकारकः तस्य तद्दयितं रूपं महाभागवतः असुरः पश्यन् भक्तिसमायुक्तः स्तौति तद्गुणतत्त्ववित् प्रह्लाद उवाच ॐ नमो भगवते नरसिंहाय नमः तेजस्तेजसे आविराविर्भव वज्रदंष्ट्र कर्म आशयान् रन्दय तमो ग्रस ॐ स्वाहा अभयं मम आत्मनि भूयिष्ठाः ॐ क्षौं स्वस्त्यस्तु विश्वस्य कलप्रसीदतां ध्यायन्तु भूतानि शिवं मितो धिया मनश्च भद्रं भजत अदोक्षजे आवेशतां नः मतिः अपि अहैतुकी मा आघारधार आत्मज वित्तबन्धुषो सङ्गः यदि स्यात् भगवत्प्रियेषु नः यः प्राणवृत्त्या परितुष्ट आत्मवान् सिद्ध्यति अधूरात् न तथा इन्द्रियप्रियः यत्सङ्गलब्धं निजवीर्यवैभवं तीर्थं मुहुः संस्पृशतां हि मानसं हरति अजः अन्तःश्रुतिभिः गतो अङ्गजम् को वै न सेवेत मुकुन्दविक्रमं यस्य अस्ति भक्तिः भगवती अकिञ्चना सर्वैः गुणैः तत्र समासते सुराः हरौ अभक्तस्य कुतः महद्गुणाः मनोरथेन असति धावतः बहिः हरिर्हि साक्षात् भगवान् शरीरिणामात्मा जषाणाम् इव तोयम् ईप्सितं हित्वा महान्तं यदि सज्जते गृहे तदा महत्त्वं वयसा दम्पतीनां तस्मात् रजो राग विषादमन्यो मानस्पृहा भय दैन्य आदिमूलं हित्वा गृहं संसृतिचक्रवालं नृसिंहपादं भजतां कुतो भयम् एवं दैत्यपतिः सः अपि भक्त्या अनुदिनम् ईडते नृहरिं पापमातङ्गहरिं हृत्पद्मवासिनम् केतुमाले च वर्षे हि भगवान् स्मररूपदृक् आस्ते तद्वर्षनाथानां पूजनीयश्च सर्वदा एतेन उपासते स्तोत्रजालेन च रमा अब्धिजा तद्वर्षनाथाः सततं
मानदायिका रमा उवाच ॐ ह्रां ह्रीं ह्रूं ॐ नमो भगवते हृषीकेशाय सर्वगुणविशेषैः विलज्जित आत्मने आकूतीनां चित्तीनां चेतसां विशेषाणां च अधिपतये षोडशकलाय छन्दोमयाय अन्नमयाय अमृतमयाय सर्वमयाय महसे ओजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात्। स्त्रियः व्रतैः त्वां हृषीकेश्वरं स्वतः हि आराध्य लोके पतिमाशासते अन्यं तासां न ते वै परिपान्ति अपत्यं प्रियं धन आयुंषि यतः स्वतन्त्राः स वै पतिः स्यात् अकुतो भयः स्वतः समन्ततः पाति भयातुरं जनं स एक एव यतरता मितः भयं नैव आत्मलाभात् अधिमन्यते परम्। या तस्य ते पादसरोरुह अर्हणं न कामयेत् सा अखिल कामलम्पटा तदेव ईप्सितः अर्चितः यद्भग्नयाञ्चा भगवान् प्रतप्यते मत्प्राप्तये ईशसुर असुर आदयः तप्यन्ते उग्रं तप ऐन्द्रिये दियः ऋते भगवत्पादपरायणात् न मां विदन्ति अहं त्वद्हृदया यतो अजित सत्वं ममापि अच्युत श्रीश्रीवन्दितं कराम्बुजं यत्त्वद् अधायि सात्वतां बिभर्षि मां लक्ष्मवरेण्यमायया कः ईश्वरस्य ईहितम् ऊहितुं विभुः एवं कामं स्तुवन्ति एव लोकबन्धुस्वरूपिणं प्रजापतिमुखाः वर्षनाथाः कामस्य सिद्धये रम्यके नाम वर्षे च मूर्तिं भगवतः परां मात्स्यं देवासुरैः वन्द्यां मनुः स्तौति निरन्तरं मनुरुवाच ॐ नमो भगवते मुख्यतमाय नमः सत्त्वाय प्राणाय ओजसे बलाय महामत्स्याय नमः अन्तर्बहिश्चाखिल लोकपालकैः अदृष्टरूपः विचरसि उरुस्वनः स ईश्वरः त्वं यः इदं वशे नयत् नाम्ना यथा दारुमयी नरस्त्रियं यं लोकपालाः किल मत्सरज्वराः हित्वा यतन्तो अपि पृथक् समेत्य च पातुं न शेकुः द्विपदश्चतुष्पदः सरीसृपं स्थाणु यद् अत्र दृश्यते भवान् युगान्त अर्णव ऊर्मिमालिनी क्षोणीम् इमाम् ओषधिवीरुदां निधिं मया सह उरुक्रम ते अज ओजसा तस्मै जगत्प्राणगण आत्मने नमः। एवं स्तौति च देवेशं मनुः पार्थिवसत्तमः मत्स्य अवतारं देवेशं संशयच्छेदकारणं ध्यानयोगेन देवस्य निर्धूत अशेषकल्मषः आस्ते परिचरन् भक्त्या महाभागवतोत्तमः। इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्षनं हरिवर्षकेतुमालस्य रम्यकवर्षवर्णनं नाम नवमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। दशमोऽध्यायः। श्रीनारायण उवाच हिरण्मये नाम वर्षे भगवान् कूर्मरूपधृक् आस्ते योगपतिः सो अयम् अर्यं न पूज्य ईड्यते। अर्यम उवाच ॐ नमो भगवते अकूपाराय सर्वसत्त्वगुणविशेषणाय न उपलक्षितस्थानाय नमो वष्मणे नमो भूम्ने नमो अवस्थानाय नमस्ते। यद्रूपमेतद् निजमाययार्पितम् अर्थस्वरूपं बहुरूपरूपितं संख्यानयस्य अस्ति आयथा उपलम्बनात् तस्मै नमस्ते अव्यपदेशरूपिणे। जरायुजं स्वेदजम् अण्डज उद्भिदं चराचरं देवऋषिपित्रो भूतम् ऐन्द्रियं द्यौः कंचितिः शैलसरित्समुद्रं दीपग्रह ऋक्ष इत्यभिधेय एकः यस्मिन् असंख्येयविशेषनाम रूप आकृतौ कविभिः कल्पिता इयं संख्यायया तत्त्वदृशा अपनीयते तस्मै नमः सांख्यनिदर्शनायते। एवं स्तुवति देवेशम् अर्यमा सह वर्षपैः गीयते चापि भजते सर्वभूतभवं प्रभुं। तथा उत्तरेषु कुरुषु भगवान् यज्ञपुरुषः आदिवराहरूपः असौ धरण्या पूज्यते सदा सम्पूज्य विधिवद्देवं तद्भक्त्या आर्द्रहृत्कजा
भूमिः स्तौति हरिं यज्ञवराहं दैत्यमर्दनम् भूः उवाच ॐ नमो भगवते मन्त्रतत्त्वलिङ्गाय यज्ञकृतवे महा अध्वर अवयवाय महावराहाय नमः कर्मशुक्लाय त्रियुगाय नमस्ते यस्य स्वरूपं कवयः विपश्चितः गुणेषु दारुषु इव जातवेदसं मद्नन्ति मत्ना मनसा दिदृच्छवः गूढं क्रियार्थैः नम ईरित आत्मने द्रव्य क्रिया हेतु अयन ईशकर्तृभिः मायागुणैः वस्तुभिः ईक्षित आत्मने अन्वीक्षय अंग अतिशय आत्मबुद्धिभिः निरस्तमायाकृतये नमोस्तुते करोति विश्वस्थिति संयम उदयं यस्य ईप्सितं न ईप्सितुम् ईक्षितुः गुणैः माया यथा अयः भ्रमते तद् आश्रयं ग्राव्णः नमस्ते गुणकर्म साक्षिणे प्रमत्य दैत्यं प्रतिवारणं मृदे यो मां रसायाः जगदादिसूकरः कृत्वा अग्रदंष्ट्रं निरगात् उदन्वतः क्रीडन् इव इवः प्रणतास्मि तं विभुं किं पुरुषं वर्षे अस्मिन् भगवन्तं दाशरथिं च सर्वेशं सीतारामं देवं श्रीहनुमान् आदिपुरुषं स्तौति हनुमानुवाच ॐ नमो भगवते उत्तमश्लोकाय नम इति आरुलक्षणशीलव्रताय नम उपशिक्षित आत्मने उपासितलोकाय नम साधुवादनिकषणाय नमः ब्रह्मण्यदेवाय महापुरुषाय महाभागाय नम इति यत्तद्विशुद्ध अनुभवात्मम् एकं स्वतेजसा ध्वस्तगुणव्यवस्थं प्रत्यक्प्रशान्तं सुधिया उपलम्बनं हि अनामरूपं निरहं प्रपद्ये मर्त्य अवतारस्तु इह मर्त्यशिक्षणं रक्षोवदाय एव न केवलं विभो कुतो अन्यथा स्यात् रमतः स्व आत्मनः सीताकृतानि व्यसनानि ईश्वरस्य न वैसवस आत्मवतां सुहृत्तमः सक्तः त्रिलोक्यां भगवान् वासुदेवः न स्त्रीकृतं कश्मलम् अश्नुवीत न लक्ष्मणं चापि विघातुम् अर्हति न जन्मनूनं महतः न सौभगं न वाङ् न बुद्धिः न आकृतिः तोषहेतुः तैः यद् विसृष्टानपि नः वनौकसः चकार सख्येवत लक्ष्मण अग्रजः सुरो असुरः वापि अथवा नरः अनरः सर्वात्मनायः सुकृतज्ञम् उत्तमं भजेत रामं मनुज आकृतिं हरिं यः उत्तराननयत् कौसलान् दिवं श्रीनारायण उवाच एवं किं पुरुषे सर्वे सत्यसन्धं दृढव्रतं रामं राजीवपत्राक्षं हनुमान् वानरोत्तमः स्तौति गायति भक्त्या च सम्पूजयति सर्वशः य एतत् शृणुयात् चित्रं रामचन्द्रकथानकं सर्वपापविशुद्धात्मा याति राम स लोकताम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने हिरण्मय किंपुरुष वर्षवर्णानां वर्णनं नाम दशमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।